बाहुभ्यां धन्वने मानो महन्तमुतमानो मानो श्रेघुरीकः मानो वीरान्वितभामिनावधिर्हविष्मन्तः नमो हिरण्यवाहवे सेनान्ये शान्तपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः वदोनां पदये नमो नमः पिञ्जराय धीमते पथीनां पदये नमो नमो हरिकेशायोपवीतिने पुटानां पदये नमो नमो पुरुषाय व्याधिनेनानां पदये नमो नमो भवस्य जगतां पदये नमो नमो रुद्राय तथायिते क्षेत्राणां पदये नमो नमः दूताय हन्ते वनानां पदये नमो नमो रोहिताय समतये वृक्षाणां पदये नमो नमो भुवन्तये वारिविष्कृताय औषधीनां पदये नमो नमो मन्त्रिणे वाणिजाय प्रजानां पदये नमो नमो उच्चैर्गाय नन्दयते वदीनां पदये नमो नमः गृणाय दया धावते सुखनां पदये नमो नमः सहमानाय निव्याधिन अभ्याधिनीनां पदये नमो नमो निभङ्गणे भगवाय सेनानां पदये नमो नमो निचेरवे परिचराय रण्यानां पदये नमो नमो वन्दते परिवन्दते दायोनां पदये नमो नमो निभङ्गिण विभुतिमते तस्कराणां पदये नमो नमः सिताजिभ्यो पदये नमो नमः पदये नमो नमः श्रीगणे गिरिचराय कुलुञ्चानां पदये नमो नमः युगमधिवधनवाय शमो नमो नमः आतन्वानेभ्यः प्रतिधाने शमो नमो नमः आयच्छदिवो समृतवो नमो नमो विप्रतिभ्यो विप्रतिभ्यो नमो नमः स्वपतिभ्यो जागृतवो नमो नमः शयानेभ्यः शमो नमो नमः सुदिभ्यो धामदिवशमो नमो नमः सभाभ्यः सभापतिवशमो नमो नमो श्रेभ्यो सर्वदेवशमो नमो नमः आव्याधिनेभ्यो विविधन्देवतवो नमो नमः गुणास्त्रिदेवशमो नमो नमो गणेभ्यो गणपतिवशमो नमो नमो व्रातेभ्यो व्रातपतिवशमो नमो नमो गृहेभ्यो गृहपतिवशमो नमो नमो विरूपेभ्यो विसर्वेवशमो नमो नमः श्रीनाभ्यः श्रीनानिवशमो नमो नमो रथेभ्यो अरथेवशमो नमो नमः क्षुद्रिभ्यः सङ्ग्रहेवशमो नमो नमो महभ्यो अर्भगेवशमो नमः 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 नमो नमः कुलालेभ्यः कर्मालेवशमो नमो नमो निगालेभ्यः देवशमो नमो नमः सर्यो मृगयवशमो नमो नमः सुभ्यः सुमतिवशमो नमो नमो भवाय रुद्राय च नमः सर्वाय च मधुपतये च नमो नीलग्रीवाय च सिद्धिगणाय च नमः कपर्दिने च उत्तकेशाय च नमः सहस्राक्षाय च समधन्वने च नमो वीरजयाय च शिपिविष्टाय च नमो भीष्माय च घुमते च नमो हद्वाय च वामनाय च नमो प्रियते च वर्धीयते च नमो वृद्धाय च समृद्धे च नमो उग्राय च प्रथमाय च नमः आशवे चाधिराय च नमः दिव्याय च दिव्याय च नमः ऊर्व्याय च विसर्गाय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्याय च प्रगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः स्तोभ्याय च प्रतिसर्गाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च उद्गन्ध्याय च नमः उर्वरजाय च कल्याय च नमो वन्द्याय च क्षीयाय च नमः सर्वाय च प्रतिसर्वाय च नमः आशुषेणाय च सुरथाय च नमः सूराय च उभेदिने च नमो बिल्बिने च कवचिने च नमो वर्मिणे च वरुधिने च नमः आदिताय च नमो धुन्धुवाय च अनन्याय च नमो धृढवे च पुरुषाय च नमो निसङ्गणे च बुद्धिमते च नमः तीक्ष्णे भवेशाय च नमः स्वायुधाय च सुसम्मने च नमः दुर्गाय च मध्याय च नमः काट्याय च नित्याय च नमः कुल्याय च सर्जाय च नमो नादेयाय च परिशान्ताय च नमः गोप्याय च प्रियाय च नमो प्रीत्याय च अन्याय च नमो देव्याय च विद्याय च नमो वर्क्षाय च वक्ष्याय च नमो वाच्याय च रेख्याय च नमो वासव्याय च वासवाय च नमः सोमाय सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्कवे च वसुमते च नमोग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्ते च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थ्याय च पुण्याय च नमः सख्याय च भेद्याय च नमः शिखत्याय च प्रभार्याय च नमः गुरुङ्गिलाय नमः कवरज्ञे च पुलस्तये च नमः हिरण्याय च प्रभृत्याय च नमो वर्च्याय च गोष्ठाय च नमः कल्प्याय च जिह्वाय च नमो हृदयाय च विवेक्ष्याय च नमः काट्याय च गुहरिष्ठाय च नमः शुक्ष्याय च हर्याय च नमः भव्याय च नमः नमो लोभ्याय च लोभ्याय नमो ऊर्ध्याय च। देव्याय च नमः वर्णाय च वर्णसदाय च नमो कृपाणाय च विघ्नते च नमः गितते च प्रगितते च नमः इगुरुभ्यो धनुष्यभ्यो नमो नमो वह गिरिभ्यो देवानागुरुभ्यो नमो विचनद्गेभ्यो नमो ऋणवद्गेभ्यो नमः आदिहर्तेभ्यः ग्रामे अन्तस्पदे दरिद्रनीललोहित आसां प्रजानां भेदां वसोन्नां मा भेराङ्गमाञ्जनः किञ्चनामवद इमा रुद्राय तपसे कवर्दिने क्षयधीराय प्रभरामहे मते तथा समसतिपदे चतुष्पदे विश्वं गुणं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवातरोः शिवा विश्वाहा मेकजी शिवा रुद्रशिवे तया नो मृडजीवसे परिणो रुद्रहे अवस्थिरा भगवद्भक्तोपाय मृड शिव तम शिवो नः सुमना भव परमे धन्यधाय पिनाकं प्रबलागहे नमस्ते अस्तु भगवः जाते सहस्रगुंहेतयो नमस्मन्दिवपन्तुनाः सहस्राणि सहस्रतो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असङ्ख्याता सहस्राणि रुद्रा अधिभुव्यां वाधेकां सहस्रयोजने वदनवानि तन्मसे महत्रोणशान्तरक्षे भवा अधीतेकां सहस्रयोजने वदनवानि धर्मसे नीलग्रीवाः सिद्धिकण्ठादिवं रुद्रा उपसृताः रेखां सहस्रयोजने वदनवानि धर्मसे नीलग्रीवाः सिद्धिकण्ठाः सर्वा अजः क्षमाचराः रेखां सहस्रयोजने वदनवानि धर्मसे ये वृक्षे खुदकबिन्दरा नीलग्रीवा विलोहिताः रेखां सहस्रयोजने वदनवानि धर्मसे ये भूतानाम् अधिपतयो विशिखासः कपर्दिनः रेखां सहस्रयोजने वदनवानि तन्मसि जयपतां पतिरक्षय ऐलवृदा आयुर्दत्तः रेखां सहस्रयोजने वदनवानि धर्मसे जय तीर्थानि प्रचरन्ति सर्गास्तानि खङ्गिणः रेखां सहस्रयोजने वदनवानि तन्मसि जय कुविवदन्ति पात्रे कुपिबतो जनान्न रेखां सहस्रयोजने वदनवानि तन्मसि जय एतावन्तस भूयां सतदिशो रुद्रा स्थितिरे रेखां सहस्रयोजने वदनवानि तन्मसि नमोऽस्तु रुद्रेभ्यो जय दिविजय खाम्बरखविकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशीर्दशो देशीर्दशो द्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते सन्ति गोश्चनो वेष्टितमे काञ्जम्भे नमः नमोऽस्तु रुद्रेभ्यो जय जय खाम्बरखविकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशीर्दशो देशीर्दशो द्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते सन्ति गोश्चनो वेष्टितमे काञ्जम्भे नमः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय खाम्बरखविकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशीर्दशो देशीर्दशो द्वा तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते सन्ति गोश्चनो वेष्टितमे काञ्जम्भे नमः। हरि ओम हरि ओम वयं सोमते तव मनसनं प्रजावन्तः जयमहि एकते रुद्रभाग महादेव कनिष्ठ वनिष्ठो वसुपतेः भूरि तदा लोमव्यः स्वाहा। भव्यः स्वाहा तुचे स्वाहा तुचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुभ्यः स्वाहा मागुभ्यः स्वाहा स्नाभ्यः स्वाहा स्नाभ्यः स्वाहा तभ्यः स्वाहा तभ्यः स्वाहा मधुभ्यः स्वाहा मधुभ्यः स्वाहा स्वाहा वायसे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजासाय स्वाहा व्यासाय स्वाहा उद्यासाय स्वाहा तुचे स्वाहा सोतते स्वाहा सूतमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तपसे स्वाहा धर्मानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा स्वाहा प्रायश्चिते स्वाहा भेकजाय स्वाहा जमाय स्वाहा अंधकाय स्वाहा मृतवे स्वाहा भ्रमणे स्वाहा भ्रमणाय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा। हरि ओम हरि ओम। वादिष्टमे प्रसवस्तमे प्रयतिष्टमे प्रदिष्टमे धीतिष्टमे क्रतुष्टमे ज्वालस्तमे शोकस्तमे श्रवस्तमे श्रुतिष्टमे ज्योतिष्टमे कृष्णमे नमेन कल्पन्तां प्राणस्तमे मानसमे व्यानसमे सुष्टमे चितञ्जम आधितञ्जमे वाक्चमे मनसमे चक्षुषमे श्रोत्रञ्जमे दक्षिणमे फलञ्जमे जजेन कल्पन्तां ओजसमे सहसम आत्मातमे तनुषमे सर्वतमे वर्मतमे गानिचमे तेनिचमे परोगुणिचमे शरीराणिचम आयुचमे जराचमे जगेन कल्पन्तां ज्येष्ठञ्जम आदिपत्यञ्जमे मन्युचमे भामसमे मत्समे वत्समे हेमाचमे महिमाचमे वरिमाचमे प्रतिमाचमे वरकिमाचमे द्राधिमाचमे वृद्धञ्जमे वृद्धिचमे जगेन कल्पन्तां सत्यञ्जमे रताचमे जगचमे धनञ्जमे विश्वञ्जमे महचमे क्रीडाचमे मोदशमे जातञ्जमे जनिक्षमाणञ्जमे सूतञ्जमे सुकृतञ्जमे जगेन कल्पन्तां ऋतञ्जमे मृतञ्जमे विश्वञ्जमे नामयचमे जीवातुजमे दीर्घायुत्वञ्जमे नमित्रञ्जमे भयञ्जमे सुखञ्जमे शयनञ्जमे शोकाचमे सुदिनञ्जमे जगेन कल्पन्तां जन्ताचमे धर्ताचमे क्षेमचमे धृतिचमे विद्वञ्जमे महचमे संविच्चमे धात्रञ्चमे भूषमे प्रसूषमे श्रीरञ्जमे लयचमे जगेन कल्पन्तां सञ्जमे मयचमे प्रियञ्जमे दुःखांशमे कामशमे सोमनसमे भगसमे द्रविणञ्जमे भद्राञ्जमे श्रेयसमे वश्रीयसमे यशसमे जगेन कल्पन्तां ऊर्जमे सुकृताचमे वयसमे रससमे धृताञ्जमे मधुसमे सदृशमे सप्रीतिष्टमे क्रीडिचमे विडिचमे जयत्रञ्जम ओग्भिजञ्जमे जगेन कल्पन्तां रैसमे रायसमे गुडञ्जमे गुडिचमे विभुजमे प्रभुजमे पूर्णञ्जमे पूर्णकरञ्जमे कुयमञ्जमे क्षितञ्जमे नाञ्जमे क्षुक्षमे जगेन कल्पन्तां विटञ्जमे वेद्यञ्जमे भूतञ्जमे भविष्यजमे सुखञ्जमे शुभजञ्जम ऋतञ्जम ऋतिषमे कृतञ्जमे कृतिषमे मतिषमे सुमतिषमे जगेन कल्पन्तां प्रियसमे जवासमे माघासमे तिलासमे मुद्गासमे खलवासमे प्रियङ्गवसमे नवसमे श्यामाकासमे नीवारासमे गोधूमासमे मसूरासमे जगेन कल्पन्तां अस्मासमे मृतिकासमे गिरसमे पर्वतासमे शिखतासमे वनस्पतयसमे हिरण्यञ्जमे यत्समे श्यामञ्जमे लोहञ्जमे शीर्षञ्जमे त्रपुषमे जगेन कल्पन्तां अग्निशम आपसमे वीरुषमोगणेशमे कृतवत्यासमे कृतवत्यासमे ग्राम्यासमे वसव आरण्यासमे विताञ्जमे वितिसमे भूतञ्जमे भूतिसमे जगेन कल्पन्तां वसुसमे वसतिसमे कर्मसमे शक्तिसमे तत्समे एमसमे गतिसमे जगेन कल्पन्तां अग्निसम इन्द्रसमे सोमसम इन्द्रसमे सवितासम इन्द्रसमे सरस्वती सम इन्द्रसमे भूखासम इन्द्रसमे जगेन कल्पन्तां पृथिवी सम इन्द्रसमेन्द्रसम इन्द्रसमे वरुणसम इन्द्रसमे धातासम इन्द्रसमे तुष्टासम इन्द्रसमे मारुतसम इन्द्रसमे विश्वे समे देवा इन्द्रसमे जगेन कल्पन्तां पृथिवी सम इन्द्रसमेन्दर्क्षसम इन्द्रसमे ज्योष्ठम इन्द्रसमे शमासम इन्द्रसमे नक्षत्राणि सम इन्द्रसमे दिशसम इन्द्र। जगडेन गलबन्दम अग्वं रश्मि समे धाम समे धिपति सम उपागुं समेन्द्रयाम समेन्द्रवायव समे मैत्रावरुण सम आश्विन समे प्रस्थान समे सुग्र समे मान्धे समे जगडेन गलबन्दम आग्रण समे वैश्वदेव समे ध्रुव समे वैश्वानर सम ऐन्द्राग्न समे महावैश्वदेव समे मरुत्वतीया समे निष्केवल्य समे सावित्र समे सारस्वत समे मातृवत समे आर्योदन समे जगडेन गलबन्दम ध्रुव समे समसा समे वायुव्यानि समे द्रोणकल समे ग्रावाण समे दिगमणे समे भूतभृतम आधवनीय समे वेदि समे अपराहि समे बबर समे स्वगाकार समे अग्नि समे घरम समे कसमे सूर्य समे प्राण समे समेत समे पृथ्वी समे समे दुख समे द्यौ समे कुलयः षट्परयो दिशि समे नगलबन्ताम्बा भुक्तञ्चमरितवशमे तपसमे संवत्सर समे होरात्रे ओर्वटे बृहतरान्तरे समे एकादमे तिस्रदमे तिस्रदमे पञ्चदमे पञ्चदमे सप्तदमे सप्तदमे नवदमे नवसम एकादशतम एकादशतमे त्रयोदशतमे त्रयोदशतमे पञ्चदशतमे पञ्चदशतमे सप्तदशतमे सप्तदशतमे नवदशतमे नवदशतम एकविंशतितम एकविंशतितमे त्रयोविंशतितमे त्रयोविंशतितमे पञ्चविंशतितमे पञ्चविंशतितमे सप्तविंशतितमे सप्तविंशतितमे नवविंशतितमे नवविंशतितम एकत्रिंशतम एकत्रिंशतमे त्रयस्त्रिंशतमे द्वितीये नगलबन्ताम्बा चतुर्दशमे ष्टौचमे ष्टौचमे द्वादशतमे द्वादशतमे षोडशतमे षोडशतमे विंशतितमे विंशतितमे चतुर्विंशतितमे चतुर्विंशतितमे षड्विंशतितमे षड्विंशतितमे द्वात्रिंशतमे द्वात्रिंशतमे षट्त्रिंशतमे षट्त्रिंशतमे चत्वारिंशतमे चत्वारिंशतमे चतुश्चत्वारिंशतमे चतुश्चत्वारिंशतमे अष्टाचत्वारिंशतमे जग्नेन गलबन्ताम द्रविष्टमे द्रवितमे द्यवार्तमे दितोहितमे पञ्चाभितमे पञ्चाभितमे त्रिवशतमे त्रिवशतमे तृतीयवर्षमे दौहितमे द्वितीयेन गलबन्ताम प्रणवातमे प्रणोहितमे उक्षातमे वसातमे ऋतवतमे मेहतमे नड्वातमे धेनुतमे जग्नेन गलबन्ताम वाजाय स्वाहा वृषभाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्मदये स्वाहा बुद्धाय स्वाहा मुदाय वेनवंशिनाय स्वाहा विनवंशिन आज्ञाय स्वाहा जय भुवनाय स्वाहा भुवनपतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा वेदेराणि मित्राणि ऊर्जे त्वा वृणे त्वा प्रदानान् त्वाधिपत्याय आयुर्जग्नेन गलपदां प्राणोजग्नेन गलपदां चक्षुर्जग्नेन गलपदां श्रोत्राञ्जग्नेन गलपदां वाग्जग्नेन गलपदां मनोजग्नेन गलपदां आत्माजग्नेन गलपदां ब्रह्माजग्नेन गलपदां ज्योतिर्जग्नेन गलपदां गोसर्जग्नेन गलपदां प्रणजग्नेन गलपदां जग्नोजग्नेन गलपदां सोमशदजचरिक्षसामचबृहतरधरन्तरञ्च स्मृतिवा अगन्मामृदा अभोम प्रजापतेः प्रजा अभूमवेत् स्वाहा। हरि ओम मारिचंबाचं प्रपद्ये मनोजो सामत्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोदः सौतो मयि प्राणं वानो यन्मे चित्रां जगतो हिंसुतं सत्त्वादिते ददातु स्वाहा। दयानश्राभूधूति सदावता सदागया सत्यावता मातरो शांतिरांतरिक्षं शांतिः पृथिवी शांतिरापः शांतिरोगदयः शांतिः वनस्पतयः शांतिर्विश्वे देवाः शांति ब्रह्म शांतिः सर्वगुं शांतिः शांतिरेव शांतिः सामा शांतिरेति ओम सर्वे कामा एकवेदानां गुरसो साम सर्वे कामेन सद्वेदानां गुरसेना विकिञ्चति। ओम धृते त्रिगुणं पितृमा चक्षुः सर्वाणि भूतानि समीक्षन्तानि सर्वाणि भूतानि समीक्ष्य पितृचक्षुषा समीक्षामहि कृते त्रिगुणं माजोक्ते सन्दिव्या संजोक्ते सन्दिव्या सम्मानमसे हर्षे दोज्ये नमसे हर्षे नादं दुहिते पापकोऽस्मं शिवो भव नमसे अस्य विद्युते नमः तन्वे नमः स्व समीयसे यतो समीयसे ततो नो वयं गुरु शन्नः गुरु प्रजाभ्यो वयं नः पशुभ्यः सुमित्रियाण आपो वदय सन्तु गुरु प्रियात्मं सन्तु जोस्मान् दिग्मातक्षणदेव हितं वरदाजुग्रं सरदा सदं सरदा सदगुं शृणुयाम सरदा सदं प्रपवाम सरदा सदं दीनाः श्याम सरदा सदं भूय सरदा सदाकारी ओम स्वस्ति न इन्द्रो विश्रवाः स्वस्तिनः पूषा विश्ववेदाः स्वस्तिनतारक्षो वर्णनेमिः स्वस्तिनो बृहस्पतिर्ददातोऽम्बयः पृथिव्याम्बयो गदेगुभयो दिवन्तर्घेवयोदाः वयसुरेः वरदा सन्दमयम् ओम शोरदानमसि विष्णोः सप्रेतो सूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णुमित्रा ओम देवता वातो देवता सूर्यो देवता चन्द्रमा देवता भद्रो देवता रुद्रा देवता दिशा देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नास्य भवे भवस्तमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो न घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्व सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा। ओम ब्रह्मा शिवोम ओम शिवो नाम सुसुवाधिस्ते पिता नमस्ते अस्तु निवर्तयाम्यायुधे नाध्याय प्रजननाय रायस्पोषाय सुप्रजास्त्वाय सुवीर्याय ओम विश्वानि देव सवितर्दुरिता निपरासुव जदभदरान्धन आशुव ओम शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि। ओम सर्वे खावा एकवेदाना गुणरसो जत्साम सर्वे कामे वैनमे तद्वेदाना गुणरसेना विषिञ्चति। ओम शांति ओम शांति ओम।